आदरणीय श्री राजाराम शुक्ल महोदय, मान्यवर गोपबंधु महोदय, मान्यवर गंगाधर पंड महोदय, मान्यवर श्रेयांश द्विवेदी महोदय, मान्यवर शिवकांत द्विवेदी महोदय, सभायाम् उपस्थिताः महान्तः सर्वे विद्वांसः, प्राध्यापकाः, सर्वानपि अहं सप्रश्रयम् अभिवादये। एषः कश्चन विशिष्टः अवसरः, विशिष्टः समयः। अस्मिन् सन्दर्भे संपूर्णानंद संस्कृत विश्वविद्यालयेन यः विश्वविद्यालयः NAC एक्रेडिशन मध्ये प्रान्ते उत्तर प्रदेशे सर्वप्रथमः, किंच इदमिदानीं वर्तमान कुलपतेः नेतृत्वेन विश्वविद्यालयः ऋणभारतः मुक्तः, अनियमिततातः मुक्तः, अव्यवस्थाभ्यः मुक्तः, शैक्षिक गतिविधिषु प्रतिदिनम् अग्रेसर रूपेण अग्रे अग्रे गच्छन् अस्ति। तादृशेन एतेन संस्कृत विश्वविद्यालयेन नूतन शिक्षण नीति संदर्भे नूतन राष्ट्रीय शिक्षा नीति संदर्भे एषः कार्यक्रमः आयोजितः इति प्रथमं विश्वविद्यालयस्य अभिनन्दनं करोमि। किंच या राष्ट्रीय शिक्षा नीतिः इदमिदानीं प्रकाशिता, बहूनां वर्षाणां 30 वर्षाणाम् अनन्तरम् एतादृशी काचित् राष्ट्रीय शिक्षा नीतिः प्रकाशिता। तदर्थमपि 3-4 वर्षाणि देशे सर्वत्र विचारमन्थनं कृतं। तदनन्तरम् एषा नीतिः इदानीम् आगता, यस्यां नीतौ प्रप्रथमवारं संस्कृत विषये, संस्कृतस्थ ज्ञान विषये अत्यंत विस्तरेण उपस्थापनं कृतं। योग्य रूपेण, औचित्यपूर्ण रूपेण संस्कृत पक्षः प्रतिपादितः। अतः तस्याः राष्ट्रीय शिक्षा नीतेः वयं सर्वे अपि पूर्ण हृदयेन, पूर्ण रूपेण, पूर्णायाः नीतेः स्वागतं कुर्मः। अद्य अस्माकं चिन्तनस्य, परिसंवादस्य आधारद्वयं भवेत् इति प्रारम्भे अहं निवेदयामि। प्रथमः आधारः देशकाल परिस्थितिषु यानि परिवर्तनानि अभवन् तानि परिवर्तनानि अस्माभिः अङ्गीकरणीयानि इति प्रथमः विषयः। देशकाल परिस्थितिषु जातानि परिवर्तनानि अङ्गीकरणीयानि अस्माभिः। यतः बहुधा वयं संस्कृत विषये अत्यन्तं चिन्ताक्रान्ताः इति कारणेन भाववशाः भूत्वा भावपूर्णं वार्तालापं कुर्मः। अहमपि तथा करोमि, सहजमेतत्। तदा अस्माकं यत् जीवन लक्ष्यमासीत्, अस्ति, यदर्थं वयं सर्वे अपि परिश्रमं कुर्मः,
तदस्ति शास्त्र संरक्षणं शास्त्र संवर्धनम् अस्माकं भारतस्य सनातन ज्ञान परंपरा अग्रे अपि अनुवर्तेत संवर्धेत इति तद अस्माकं लक्ष्यं भवति। परन्तु भारतस्य चिन्तनं कथं भवति? भारते ब्रिटिश काले या शिक्षा व्यवस्था कल्पिता सा एव शिक्षा व्यवस्था इदानीम् अनुवर्तते। तथापि प्रप्रथमवारं शिक्षा नीतौ भारतीयताम् आनेतुं भारतीय चिन्तनाम् आधारेण भारतीय शिक्षा व्यवस्था कल्पनीया इति प्राचीन अर्वाचीनयोः संगमरूपेण पूर्व पश्चिमयोः ज्ञानयोः संगमरूपेण एषा शिक्षा नीतिः आगता। तथापि एषा अपि शिक्षा व्यवस्था इदानीं पूर्णतः न परिवृत्ता, दिक्परिवर्तनं योग्यदिशि जायमानमस्ति। तथापि वर्तमाना शिक्षा व्यवस्था अस्ति, एषा व्यवस्था किं निमित्तं? भव्यस्य भारतस्य निर्माणाय, समृद्ध भारत निर्माणाय, विश्वाग्रेसर भारत निर्माणाय, सशक्त भारत निर्माणाय, राष्ट्र जीवनस्य सर्व क्षेत्रेषु यादृशानां जनानाम् आवश्यकता अस्ति, तादृशस्य कौशलवतां ज्ञानवतां समर्थानां जनानां निर्माणाय खलु एषा शिक्षा व्यवस्था अस्ति। तर्हि अस्माकं चिन्तनं किञ्चन अस्ति, वर्तमान शिक्षा व्यवस्थायाः चिन्तनं, भारतस्य आकांक्षाः, भारतस्य अपेक्षाः अन्यत् किञ्चित् अस्ति। तर्हि एतत् यत् द्वन्द्वमस्ति अस्माभिः, यद्यपि व्यक्तिगतरूपेण अस्माकं मनसि सः स्वप्नः अस्ति, तत् सः संकल्पः अस्ति, शास्त्र संरक्षणं करणीयमिति, तदर्थमेव अस्माकं जीवनमस्ति, तद् करिष्यामः च। परन्तु या विश्वविद्यालयीय शिक्षा व्यवस्था अस्ति अथवा प्राथमिकतः आरभ्य उच्चशिक्षा पर्यन्तं या शिक्षा व्यवस्था अस्ति, या शिक्षा नीतिः इदानीं प्रस्तुता, तस्याः उद्देशः यः अस्ति तदनुगुणम् अस्माभिः चिन्तनम् अपि करणीयम्। अतः कालदेश परिस्थितिषु यानि परिवर्तनानि आगतानि, परिवृत्तं भारतं किमस्ति, परिवर्तमानं भारतं यदस्ति, एतस्य स्वीकारः अस्माभिः यावत् न क्रियते तावत् वयं द्वन्द्वेन इतो भ्रष्टाः ततो भ्रष्टाः भवेम। तद् न भवेत् इति प्रथममेव मम निवेदनम्। अतः प्रथम आधारः भारतस्य आकांक्षाः अपेक्षाः मनसि निधाय तदपेक्षित जनानां निर्माणम् इति एकः विषयः। अपरः विषयः, इदानीं या शिक्षा नीतिः प्रकाशिता, एतस्यां शिक्षा नीत्यां ये उत्तमाः अवसराः, उत्तमाः विषयाः कल्पिताः सन्ति, सः द्वितीयः आधारः। तदाधारेण अस्माभिः चिन्तनं करणीयम् इति मम प्रारम्भे निवेदनम्। तर्हि एतस्यां नीतौ यद्यपि भवन्तः पठितवन्तः स्युः, ज्ञातवन्तः एव स्युः, तथापि मुख्यभूतान् कतिचन अंशान् वदामि। यथा एकम् अंशम् अहम् आरम्भे एव उक्तवान्, आरम्भतः अन्तपर्यन्तं भारतीय चिन्तनं, भारतीय दर्शनं, भारतीय विचारं, भारतीय व्यवस्थाम् आनेतुं कश्चन महान् प्रयत्नः विहितः। शब्दाः अपि यत् भवद्भिः तत्र प्रियाम्बल् इति उपोद्घाततः आरभ्य मध्ये मध्ये शब्दाः प्रयुक्ताः, तेषाम् अवलोकनेन भवद्भिः एतद् अवगतं स्यात् इति
कश्चन एकः अंशः। अपरः अंशः, यः अंशः मान्य प्रधानमंत्री महोदयेन गत सप्ताहे यूजीसी द्वारा आयोजिते राष्ट्रीय परिसंवादे भाषमाणेन मोदी महोदयेन उक्तः अंशः, मध्ये भाषण मध्ये सः एकम् अंशम् उक्तवान्, अभी तक नाम अद्य पर्यन्तं किं चिन्तनीयम् इति विषये अस्माकम् अवधानमासीत्, इतः परं कथं चिन्तनीयम् इति विषये अत्र शिक्षानीतौ उक्तमस्ति, चिन्तितमस्ति। किं चिन्तनीयम् इत्यपेक्षयापि अत्र इदानीं शिफ्ट अभवत्, विचारस्य अवधानस्य फोकस शिफ्ट अभवत्, कथं चिन्तनीयम् इति। किं कथम् इति एतमेव शब्दद्वयं स्वीकरोति चेदपि तस्य संस्कृतशिक्षायाः अस्माकं महान् सम्बन्धः अस्ति। यतः एतावत् पर्यन्तं संस्कृतक्षेत्रे बहूनाम् अस्मदीयानाम् अस्माकम् एकेडमिक् कौन्सिल् इत्यादीनाम् अवधानं किं पाठनीयम् इति विषये आसीत्। इतः परं कथं पाठनीयम् इति विषये अवधानम् अधिकं भवेत्। एवं किं कथम् इत्यत्र अग्रिम 10 वर्षाणि कथम् इति पदम् अधिकं महत्त्वं भजेत इति मम निवेदनम् भवतु। एवम् अत्र सम्पूर्ण शिक्षा नीतौ बहूनि एतादृशानि वैशिष्ट्यानि सन्ति। पूर्व शिक्षा नीति भिन्नानि अत्रैव सर्वप्रथमं लभ्यमानानि, किंच संस्कृत शिक्षा संदर्भे तत्र अत्यधिकतया सर्वप्रधानतया 4th अध्याये 17 अनुच्छेदे, तदनन्तरं 22 अध्याये तत्र 22तमे अध्याये 15 अनुच्छेदे च एवं उक्त अध्यायद्वये अनुच्छेदद्वये संस्कृत विषये अत्यधिकतया साक्षात् वर्णितम्। अन्यत्र बहुत्र संस्कृतस्य उल्लेखः आगतः अस्ति, अन्येषु अनुच्छेदेषु प्रत्यक्षतया आगतः अस्ति, अथवा क्वचित् परोक्षतया संस्कृत वाङ्मयस्थ विषयाणाम् उल्लेखमाध्य द्वारा, यथा दर्शनं, कला, योगः, आयुर्वेदः, गणितम् इति बहवः विषयाः उल्लिखिताः। ते विषयाः अपि संस्कृत सम्बद्धाः इति कारणेन परोक्षतया अपि संस्कृत सम्बद्ध विषयाणां तत्र उल्लेखः अस्ति। इदानीम् एवं तत्र स्कूल शिक्षा संदर्भे प्रधानतया त्रिभाषा सूत्रस्य उल्लेखः अस्ति। त्रिभाषा सूत्रे संस्कृतस्य विकल्पः आरम्भतः अन्तपर्यन्तमपि भवेत् इति उक्तमस्ति। अपर स्थानद्वये त्रिभाषा सूत्रस्य उल्लेखः अभवत्। 4th अध्याये अपि अस्ति, 22तमे अध्याये अपि अस्ति। उभयत्र अपि प्रथमस्तरतः नाम तत्र माध्यमिक प्रथमस्तरतः स्नातकोत्तरस्तरपर्यन्तं सर्वस्तरेषु संस्कृतस्य पाठन व्यवस्था भवेत् इति संस्कृत विषयकः आग्रहः दर्शितः अस्ति। एतदपि अस्माकं दृष्ट्या उत्तमः, स्वागतार्हः, लाभकरः, लाभदायकः अंशः। पुनश्च इदानीं शिक्षा नीतौ तत्र त्रिभाषा सूत्रे संस्कृत विकल्पः दत्तः, एकः महान् विषयः। सर्वप्रथमम् इदं प्रथमतया संस्कृत नॉलेज सिस्टम्स इति शब्दः शिक्षा नीतौ आगतः। इंडियन नॉलेज सिस्टम्स इति शब्द प्रयोगः
बहोः कालात् बहुभिः बहुषु स्थानेषु बह्वीषु नीतिषु प्रयुक्तः, परन्तु संस्कृत नॉलेज सिस्टम्स इति शब्द प्रयोगः इदं प्रथमतया जातः। एतदपि अस्माभिः अवगन्तव्यम्। अस्माकं एतादृशानि यानि यानि याः अभियाचनाः आसन् शिक्षा नीति लेखक गणस्य सकाशे, ते अस्माकं एतादृशान् बहून् अथवा बह्वीः अभियाचनाः ते स्वीकृतवन्तः। तत्र एका अभियाचना एषा आसीत्, वयम् एतत् इंडियन नॉलेज सिस्टम्स इति किमर्थं वदेम? भारतीय ज्ञान भण्डारस्य ये विषयाः सन्ति, प्राचीन भारतस्य ज्ञान शाखाः याः सन्ति, ताः सर्वाः अपि संस्कृतमूलाः। गिव क्रेडिट टू संस्कृत, why don't you give credit to other संस्कृतम् इति प्रश्नः कृतः। अतः एतत् संस्कृत नॉलेज सिस्टम्स इति वक्तव्यम् इति प्रार्थना आसीत्। इंडियन नॉलेज सिस्टम्स इति कथनस्य तात्पर्यं तेषां संस्कृतेतर भाषास्वपि प्राचीन भारतस्य ज्ञानानि सन्ति, तमिळ भाषायाम् अथवा इतर प्राकृत भाषायां, पाली भाषायां, तमिळ भाषायां, तत्र ट्रैबल इति वनवासी गिरिवासी आदिवासी इत्यादीनां भाषासु अपि ज्ञानमस्ति। तद् वयं स्वीकुर्मः। एवं ज्ञानं सर्वत्र अस्ति, परन्तु वयं संस्कृत वाङ्मये विद्यमान ज्ञान विषये संस्कृत नॉलेज सिस्टम्स इति वयं वक्तुम् इच्छामः। यतः अस्माकं तत्र तत् ज्ञान तत् वदामः चेदेव जनाः संस्कृतं पठन्ति, अन्यथा संस्कृत तया दृष्ट्या इदानीं संस्कृत नॉलेज सिस्टम्स इति नूतन शिक्षा नीतौ यः शब्द प्रयोगः कृतः, सः शब्द प्रयोगः अस्माभिः ग्रहीतव्यः। पश्यतु, एतत् सर्वमपि व्यूहरचना रूपेण, रणनीति रूपेण अस्माभिः चिन्तनं करणीयं भवति, शब्द प्रयोगः करणीयः भवति, नरेटिव बिल्डिंग करणीयं भवति, परसेप्शन बिल्डिंग करणीयं भवति। इदानीं बौद्धिक युद्धं प्रचलति, बौद्धिक स्पर्धा प्रचलति। अत्र भिन्न भिन्न संस्कृत विषये दुराग्रहवन्तः जनाः भिन्न भिन्न नरेटिव डिबेट परिचर्चा निर्माणं कुर्वन्ति माध्यमेषु। ते भिन्न भिन्न नूतन पद प्रयोगं कुर्वन्ति। एतत् सर्वमपि अवगत्य अस्माभिरपि कानि पदानि चर्चायाम् आनेतव्यानि, यदा पद परिवर्तनं भवति, चर्चायाः दिक् परिवर्तनं भवति। संक्षेपेण एतावदेव वदामि। भवन्तः सूक्ष्मग्राहिणः एतत् सर्वम् अवगन्तुं शक्नुवन्ति। अतः अत्र यः पदप्रयोगः कृतः, सः पदप्रयोगः अस्माभिः सर्वैः ग्रहीतव्यः। अग्रे संस्कृत नॉलेज सिस्टम्स इत्यस्य महान् प्रचारः करणीयः। सन्दर्भवशात् वदामि, पदप्रयोगः यः कृतः सः ग्रहीतव्यः, प्रसारणीयः इति। उदाहरणार्थं आकाशवाण्याम् इदानीं मासात् आरभ्य नूतनतया कश्चन कार्यक्रमः, साप्ताहिक कार्यक्रमः, संस्कृत साप्ताहिक कार्यक्रमः निश्चितः। प्रति शनिवासरं प्रातः भवति। इदानीं संस्कृत दिन संदर्भे, संस्कृत दिवस संदर्भे यः कार्यक्रमः आसीत् आकाशवाण्यां प्रातःकाले, कार्यक्रमस्य नाम आसीत् बहुजन भाषा संस्कृत भाषा इति। स्मरन्तु, बहुजन भाषा संस्कृत भाषा इति कार्यक्रमस्य नाम दत्तम्। बहुजन भाषा शब्दः इदानीम् अस्माभिः ग्रहीतव्यः। प्रथमवारम् एतादृश कश्चन शब्दः संस्कृतस्य विशेषणत्वेन प्रयुक्तः। एषः शब्दः बहुदूरम् अस्माकं विचारं नेतुं शक्नोति। एतस्य सामाजिक महत्त्वमस्ति। अपि च एतत् कथं बहुजन भाषा इति प्राचीनकाले कथम् आसीत्,
बहुवीनां समस्यानां बहूनां प्रश्नानाम् उत्तरं ददाति बहुजनभाषा संस्कृतभाषा इति पदप्रयोगः। एतत् बहुजनभाषा आसीत् अस्ति इति वयं सप्रमाणं निरूपयितुमपि शक्नुमः। तो एवं उदाहरणाय अहम् एवम् उक्तवान् यत् नूतन पदप्रयोगः बुद्ध्या ये क्रियन्ते ते पुनः अस्माभिः अग्रे नेतव्याः। एतस्यां शिक्षणनीतौ विद्यमानः कश्चन विशिष्टः पदप्रयोगः संस्कृत नॉलेज सिस्टम्स। तर्हि एतत् संस्कृत नॉलेज सिस्टम्स अस्माभिः एतदाधारेण अग्रे बहु शोधकार्याणि स्वीकर्तुं शक्यन्ते। तत्र कश्चन महान् अवसरः अस्ति। किञ्च अग्रे ये विषयाः आगच्छन्ति अत्र उदाहरणार्थं सिंगल स्ट्री अत्र शिक्षानीतौ उक्तमस्ति 22 अध्याये 15 अनुच्छेदे उक्तमस्ति सिंगल स्ट्रीम संस्कृत विद्यालय विश्वविद्यालय मल्टी डिसिप्लिनरी विश्वविद्यालय रूपेण परिवृत्तानि भवेयुः। बहुविषयक विद्यालयाः भवेयुः। एक विषयक संस्कृत विश्वविद्यालयः, एक विषयक संस्कृत महाविद्यालयः, बहुविषयक महाविद्यालयः भवेत्, बहुविषयक विश्वविद्यालयः भवेत् इति उक्तम्। तर्हि पुनश्च तत्रैव उक्तं संस्कृतम् एवं पृथक्भूतं संस्कृत विद्यालयः संस्कृत विश्वविद्यालयः पृथक्भूतः न भवेत्, मुख्यधारायाम् आगच्छेत् अर्थ इति उक्तं। तस्य अर्थः कः? तस्य निरूपणमपि अस्माभिरेव करणीयम्, अस्माभिः चर्चा करणीया। तत्र तावदेव उक्तम्, इतोपि अधिकं विवरणं तत्र न कृतम्। इदानीम् अस्माकम् उत्तरदायित्वम् अस्ति तस्य अर्थः कः इति सम्पूर्ण भारतं प्रति वयं वदेम। अस्माकम् उत्तरदायित्वम् इदानीम् अस्माकम् एकः महान् अवसरः संस्कृतस्य चित्रपरिवर्तनाय, संस्कृत वाङ्मयस्थ ज्ञानभण्डारस्य द्वार उद्घाटनाय। एतस्य अस्माभिः इदानीं निरूपणं करणीयम्। बहुविषयक संस्कृत विश्वविद्यालयः कथं भवेत् इति वयं तस्य व्याख्यानं कुर्याम। अस्माकं अपेक्षानुगुणम्, अस्माकं नियमानुगुणम्, अस्माकं नीत्यनुगुणम् अग्रिमनीतिनिर्णयः भवेत्। अतः अस्माभिः तत्र तद्विषये लीड् स्वीकरणीयम्। इदानीं मुख्यधारायां संस्कृतस्य आनयनम् इत्यस्य कः आशयः भवितुमर्हति इति पृष्टे सति संस्कृतशिक्षणम् इदानीं मुख्यधारायां संस्कृतशिक्षणं कुत्र कुत्र अस्ति इत्युक्ते संस्कृतपाठशालासु अस्ति, संस्कृत विद्यालय महाविद्यालय विश्वविद्यालयः इति। परन्तु तत् मुख्यधारा शिक्षणम् इति कथनीयम् उत न इति पृष्टे सति जनानां चिन्तनं मुख्यधारा शिक्षणम् इत्युक्ते यत् जनरल रूपेण सामान्य रूपेण शिक्षणं भवति, यत्र सार्वत्रिक रूपेण जनानां गमनं भवति, तादृश कला विज्ञान वाणिज्यादि विषयाणाम् अपि च व्यावसायिक विषयाणां ये पाठ्यक्रमाः भवन्ति, यत्र 99% जनानां गमनं भवति, तां धारां मुख्यधारा शिक्षणम् इति जनाः परिगणयन्ति। तत्र संस्कृतम् ऐच्छिक भाषा रूपेण इदानीं पाठ्यते, परन्तु व्यावसायिक महाविद्यालयादिषु नास्ति, विज्ञान शाखाभिः सह नास्ति, वाणिज्य शाखाभिः सह नास्ति। कला शाखायां कला विभागे इतिहासादि विषयैः सह एक भाषा रूपेण अस्ति, परन्तु मुख्यधारायाः बहुभाग पाठ्यक्रमेषु संस्कृतस्य प्रकृतं सम्बन्धः नास्ति। इदानीं तस्यां मुख्यधारायां बहुषु पाठ्यक्रमेषु संस्कृतम् आनेतव्यं चेत् एतस्यां शिक्षण अपि च आनेतव्यम् इति अत्र शिक्षानीतौ उक्तं चेत् तदर्थं
मार्गः कल्पितः वा एतस्यां शिक्षानीतौ इति पृच्छति चेत् अस्ति, मार्गः अस्ति, अस्माभिः तद् अवगन्तव्यम्, अवसरस्य उपयोगः करणीयः। कथम्? इदानीम् अत्र एतस्यामेव नीतौ क्रेडिट बेस्ड एजुकेशन सिस्टम विषयः तत्र उल्लिखितः अस्ति। क्रेडिट ट्रान्स्फर कर्तुं शक्यते, क्रेडिट निमित्तं भिन्न भिन्न कोर्सस् पठितुं शक्नुवन्ति। मुख्य विषयस्य अध्ययनेन सह क्रेडिट निमित्तं अतिरिक्त अन्य विषयं पठितुं शक्नोति इति काचित् व्यवस्था तत्र कल्पिता। तर्हि वयं सम्पूर्णानन्द विश्वविद्यालयेन मुख्यधारा शिक्षणे विद्यमानानां छात्राणां कृते क्रेडिट बेस्ड कोर्सस् वयं ऑफर कुर्मः इति चिन्तयतु। तदा ऑनलाइन माध्यमेन, तत्र जालपुट माध्यमेन सर्टिफिकेट कोर्स रूपेण, शॉर्ट कोर्स रूपेण भिन्न भिन्न पाठ्यक्रमाणां तत्र परिकल्पना अस्ति। तर्हि तत्र ते सर्वे इदानीं पठितुं शक्नुवन्ति। तदा तेषां कृते यदा एवं कोर्सस् ऑफर कुर्मः, संस्कृत नॉलेज सिस्टम्स मध्ये यावन्तः विषयाः आगन्तुमर्हन्ति 10-15 विषयाणां तत्र उल्लेखः कृतः। 30-50 विषयान् तु वयमपि सूचीं कर्तुं शक्नुमः। संस्कृत नॉलेज सिस्टम्स इत्यत्र के विषयाः भवितुमर्हन्ति इति भवन्तः अपि विषय सूचीं कर्तुं शक्नुवन्ति। तर्हि तेषु 50 विषयेषु 50 पाठ्यक्रमान् सज्जीकृत्य ऑनलाइन रूपेण क्रेडिट निमित्तं यदि वयं व्यावसायिक विद्यालय छात्राणां कृते अथवा मुख्यधारा शिक्षक छात्राणां कृते वयं दद्मः, तर्हि देशे सर्वत्र ते एतत् पठेयुः। अस्माकम् एक नूतन मार्गः संस्कृतस्य उद्घाटितः भविष्यति। एवं तत्र अवसरः कल्पितः। अपरः अवसरः कल्पितः ड्युअल डिग्री प्रोग्राम अस्ति। तत्र प्रधानतया रेग्युलर मोड मध्ये एकं पाठ्यक्रमं पठति चेत् ऑनलाइन माध्यमेन द्वितीयम् एकं डिग्री अपि स्वीकर्तुं शक्नोति इति कश्चन अवसरः आगमिष्यति। तदपि अत्र चिन्तितमस्ति। तर्हि अस्माकं कृते तदपि कश्चन द्वितीयः अवसरः भविष्यति। तत्रापि बहुविध नूतन पाठ्यक्रमान् वयं रचयितुं शक्नुमः। विद्यमान पाठ्यक्रमाः ये अस्माकं सन्ति, भाषा काव्य शास्त्रादीनां विद्यमान पाठ्यक्रमान् अपि वयम् एवं ऑनलाइन मोड मध्ये प्रदातुं शक्नुमः। अथवा संस्कृत नॉलेज सिस्टम्स आधारित पाठ्यक्रमान् अपि तत्र दातुं शक्नुमः। अथवा टेक्स्ट बेस्ड नूतन संकल्पना, इदानीं सा एतत् नास्ति। टेक्स्ट बेस्ड कोर्सस् इति भिन्न भिन्न शास्त्राणां भिन्न भिन्न संस्कृत वाङ्मयस्य इदानीं प्रथमतया अस्माकं पुरतः प्रसिद्ध ग्रन्थाः एव पाठ्यक्रमे ये ग्रन्थाः इदानीं निर्दिष्टाः सन्ति ते एव अस्माकं पुरतः आयान्ति। तद् भिन्नाः अपि जनैः अपेक्ष्यमाणाः बहवः संस्कृत ग्रन्थाः सन्ति, यान् ग्रन्थान् जनाः पठितुमिच्छन्ति। जनाः कियन्तः पठितुमिच्छन्ति, किं किं पठितुमिच्छन्ति, संस्कृत ज्ञानम् अस्माकं कल्पना नास्ति। प्रथमं वयम् एतत् कीदृशम् अद्भुतं मार्केट् अस्ति अस्माकम् इति एतद् अस्माभिः प्रथमम् अवगन्तव्यम्। उदाहरणद्वयं वदामि। सम्पूर्णानन्द विश्वविद्यालयस्य सर्वे प्राध्यापकाः एतत् शृणुयुः, अवगच्छेयुः, चर्चां कुर्युः। हार्वर्ड विश्वविद्यालयेन मासद्वय पूर्वम् एकः पाठ्यक्रमः घोषितः। हिन्दुइजम् थ्रू इट्स् स्क्रिप्चर्स् इति पाठ्यक्रमस्य नाम। एकमासात्मक पाठ्यक्रमः शिक्षणस्य। तत्र सप्ताहे 5 घण्टानां वा 4-5 घण्टानां किमपि पाठनं भवति। एकमासं यावत् भवति। तत्र पाठश्रवणं निःशुल्कं कर्तुं शक्नुवन्ति। एकमासात्मक पाठ्यक्रमः।
प्रमाणपत्रम् आवश्यकं चेत् निर्दिष्टं किञ्चित् $49 शुल्कं दत्वा परीक्षा स्वीकरणीया, तर्हि प्रमाणपत्रं प्राप्तुं शक्नुवन्ति इति तत्र कोर्स् सामान्य विवरणं। तत्र कति जनाः पञ्जीकरणं कृतवन्तः इति भवन्तः तत्र वेब्सैट् गत्वा पश्यन्तु। 5 दिनपूर्वम् अहं दृष्टवान् 1,38,000 जनाः रिजिस्ट्रेशन् कृतवन्तः। कल्पनां कुर्वन्ति वा? कर्तुं शक्नुवन्ति? वस्तुतः तद् अस्माकं कार्यमासीत्। हिन्दुइजम् थ्रू इट्स् स्क्रिप्चर्स् वयम् आजीवनं तदेव पाठयन्तः स्मः, परन्तु वयं तत् जगतः कृते न दत्तवन्तः। हार्वर्ड विश्वविद्यालयस्य ब्रांड नेम अस्ति, सा एका अपरा कथा, परन्तु ब्रांड बिल्डिंग अस्माभिरपि कर्तुं शक्यते। परन्तु वयम् अद्यपर्यन्तम् एतादृशं पाठ्यक्रमं न उक्तवन्तः, न कृतवन्तः स्युः। भवतां स्यात्, अहं नास्ति इति अहं न वदामि, परन्तु प्रकाशं न आगतं, तस्य प्रचारः अपि करणीयः। एतस्मिन् इदानीं प्रचारयुगः अस्ति। उदाहरणार्थम् एकम् उक्तवान्। द्वितीयम् उदाहरणं वदामि। इदानीं IIT रूर्की तथा संस्कृत भारती मिलित्वा एकं संभाषण संस्कृतम् इति सुभाषितं संस्कृतम् इति 15 दिनानां पाठ्यक्रमः, 1 घण्टायाः पाठनं प्रचारं कृतवन्तः। 15,000 जनाः तत्र पञ्जीयनं कृत्वा प्रतिदिनं पाठान् श्रुतवन्तः। तत्र अन्ते सर्वेषामपि छात्राणां लेखन परीक्षा अपि कृता, मौखिक परीक्षा अपि, ध्वनि भाषण परीक्षा अपि कृता। लेखन परीक्षा, भाषण परीक्षा अपि प्रप्रथमवारं संस्कृत क्षेत्रे एवं ऑनलाइन माध्यमेन भाषा प्रयोग क्षमतायाः परीक्षा जाता। उत्तीर्णाः सर्वे 5,000 जनाः उत्तीर्णाः। ते 5,000 जनाः इदानीं सेकेंड लेवल कोर्स रिजिस्ट्रेशन कृतवन्तः। तस्य पाठनमपि आरब्धम्। पश्यतु, डिमांड अस्ति एतादृशं। वयमपि एतादृशं सर्वं कर्तुं शक्नुमः। संस्कृत विश्वविद्यालये अपि अस्माकं कार्यमिदं वयं न कुर्वन्तः स्मः, अतः ते सर्वे कुर्वन्तः सन्ति, मार्केट् लाभं प्राप्नुवन्तः सन्ति। तर्हि एतादृशं बहुविधं पाठ्यक्रमं वयं कर्तुं शक्नुमः। अत्र शिक्षा नीतौ अपि तदर्थं कल्पितमस्ति। तर्हि क्रेडिट निमित्तम् ऑप्शनल कोर्सेस् वयं दातुं शक्नुमः, ड्युअल कोर्स मध्ये दातुं शक्नुमः। अहं किमर्थम् इदानीम् एतद्विषये वदन् अस्मि इत्युक्ते, यद्यपि आगामी मासे एतस्य आरम्भः न भवति इति चिन्तयतु, अग्रिमवर्षे इतोपि समयः भवेत्, परन्तु अस्माभिः सज्जता करणीया किल। सामग्री निर्माणाय एव कश्चन समयः गच्छति, पुनः तत्रापि पाठनं कथम् इति तदपि बहु चिन्तनीयम्। आकर्षकं पाठनं भवेत्, तदा एव छात्रसंख्या अधिका भवति। केवलं पाठ्यक्रमः इति कारणेन छात्रसंख्या न भवति, तद्विषये अहम् अनन्तरं पुनः वदामि। तो एवं सज्जतायाः इदानीमेव यदि वयम् आरम्भं कुर्मः, यदा विश्वविद्यालयेन तत्र डिस्टेंट एजुकेशन मोड मध्ये अनुमतिः स्वीकरणीया स्यात्, एवं अन्ये बहवः अंशाः चिन्तनीयाः स्युः। तत्सर्वं भविष्यत्येव, करणीयं भवति, कर्तुमपि शक्यते, परन्तु शिक्षा नीतौ एवम् अवसराः कल्पिताः इति अहम् उक्तवान्। तथैव अपरः अपि अंशः तत्र सूचितः, यत् रिफॉर्म एजुकेशनल रिफॉर्म्स् मध्ये बहवः अंशाः सन्ति एतादृशाः अस्मदनुकूलाः। उदाहरणार्थं के पाठ्यक्रमाः इदानीं कोर्स टाइटल इदानीं किमपि शास्त्री इति, आचार्य इति, एवं तत्र तत् यूजीसी अप्रूवल आवश्यकं, परन्तु तत्र पुनः कोर्स कंटेंट किं भवेत् इति विषये अस्माकं स्वायत्तता अस्ति। वयं निश्चयितुं शक्नुमः कथं पाठनीयं, तद् अस्मदधीनम् अस्ति। एवं ऑटोनॉमी अपि अत्र बहु दत्तमस्ति, यस्य उपयोगेन वयम् अस्मदपेक्षित नूतन पाठ्यक्रमाणां निर्माणं कर्तुं शक्नुमः। अपि च तदपेक्षित फाइनान्स अपि अस्माभिरेव जनरेट क्रियते चेत् सापि समस्या नास्ति। अत्र सेल्फ फाइनान्सिंग पाठ्यक्रमाः अपि बहु भवितुम् अर्हन्ति। एतेषु वस्तु हार्वर्ड विश्वविद्यालयस्य रिलीजियन डिपार्टमेंट ऑफ रिलीजियन प्रतिवर्षम् एतादृश पाठ्यक्रमैः बहु $1 मिलियन धनं सम्पादयति।
अस्माकमपि सम्पूर्ण जगति इदानीम् अहं यत् रूर्की IIT तत्र कार्यक्रमविषये उक्तवान् 15,000 जनाः 20 देशेभ्यः आगत्य भागं गृहीतवन्तः। मे मासे कोरोना सन्दर्भे तिरुपति राष्ट्रीय संस्कृत विश्वविद्यालयेन 8 वा 10 पाठ्यक्रमाः एकमासात्मक शिक्षण कार्यक्रमाः घोषिताः। केवलं 5 दिनानां सूचनया 18 देशेभ्यः 200 जनाः भागं गृहीतवन्तः, छात्रत्वेन पञ्जीयनं कृतवन्तः। एवं तत्र बहु डिमाण्ड् अस्ति विश्वे सर्वत्र। भवन्तः कल्पनां कृत्वा, अहमपि कल्पनां न कृतवान्, तिरुपति विश्वविद्यालयेन बालानां कृते बालकेन्द्रम् इति कक्ष्याः चाल्यते। ये बालाः भविष्यत्काले विश्वविद्यालयम् आगच्छेयुः इति इदानीमेव तैः स्वछात्राणां संग्रहस्य आरम्भः कृतः। अतः बालकेन्द्रम् इति 10-15 वर्षीय 8-10-12 वर्षीय बालाः तत्र ऑनलाइन संस्कृतं पठन्ति। तत्रापि ऑस्ट्रेलिया देशतः, गल्फ्तः, अमेरिकातः, आफ्रिकातः, इंग्लैंडतः केभ्यः देशेभ्यः बालाः तिरुपति विश्वविद्यालयस्य जालपुटमाध्यमेन संस्कृतं पठन्ति। सम्पूर्णानन्द विश्वविद्यालयः अपि एतत् कर्तुं शक्नोति। एवं विश्वविद्यालयः इदानीं वास्तविकरूपेण अन्वर्थकनामकः भवितुम् अर्हति। इदानीम् अवसरः आगतः अस्ति। शिक्षानीतौ अपि एतादृशाः बहवः अवसराः सन्ति। अहं केवलं कतिचन एव इदानीम् उल्लेखं कृतवान्, समयः पर्याप्तः न भवेत्, अतः बहु विस्तारं न करोमि। तत्र शोधक्षेत्रे अपि एतादृश अवसराः सन्ति, ऑनलाइन शिक्षणे अवसराः सन्ति, दूरस्थ शिक्षणे अवसराः सन्ति, मैन् स्ट्रीमिंग करणे अवसराः सन्ति। अस्माकं संस्कृत शिक्षणे मुख्य अन्य विषयान्, अत्र आधुनिक विषयान् संस्कृत माध्यमेन शिक्षणार्थम् अवसराः सन्ति। चिन्तयतु, संस्कृत छात्रः यः शास्त्री पठितवान्, आचार्य पठितवान्, अस्माभिः भिन्न प्रकारेण चिन्तनं करणीयं, नूतन प्रकारेण चिन्तनं करणीयम् इत्येतदर्थम् अहं कञ्चित् विषयम् उपस्थापयामि, अन्यथा न स्वीकरणीयम्। अत्र मया इदानीं कथ्यमान विषये गुणः कः अस्ति, भावः कः अस्ति, तर्कः कः अस्ति, तद्विषये किञ्चित् कालम् अग्रे चर्चां कुर्वन्तु। चिंतन योग्यम् अस्ति चेत् स्वीकुर्वन्तु, नो चेत् न। मम निवेदनं किम् अस्ति इत्युक्ते, इदानीं यः शास्त्री आचार्य छात्रः अस्माकं समीपे शिक्षणं प्राप्य, शिक्षणं समाप्य समाजं गत्वा सः आजीविकार्थं किं करिष्यति? अस्माकं पुरतः समस्या अस्ति। अतः आजीविकाः तु इदानीम् अत्यन्तं सीमिताः। पौरोहित्यं करणीयं, नो चेत् ज्योतिष्यं तद् करणीयं, नो चेत् विद्यालयेषु शिक्षकेण भवितव्यं। शास्त्रम् अधीत्य सः माध्यमिकविद्यालये शिक्षकः भवति, जीवने कदापि शास्त्राणाम् उपयोगं कर्तुम्, अत्र यान् ग्रन्थान् सः पठति तेषां ग्रन्थानां कदापि उपयोगं कर्तुं न शक्नोति। अतः अधीता विद्यापि परिसमाप्ता भवति। अतः एव शास्त्र परंपरा ह्रासे तदपि एकं कारणम्। अधीतं शास्त्रं रक्षितुं ते न शक्नुवन्ति। इदानीं विद्यालयेषु अपि शिक्षक नियुक्तिः न भवति, भवन्तः जानन्ति। तत्रापि कोरोना इत्यादि कारणेन अग्रे अपि संभावना बहु नास्ति। तर्हि अस्माकं छात्रः तस्य आजीविकानाम् अग्रे अपि समस्या भविष्यत्येव। तर्हि वयम् एकं कार्यं कर्तुं शक्नुमः। यदि संस्कृत शिक्षणेन सह, शास्त्र शिक्षणेन सह आधुनिक विषयम् अपि योजयामः, येन विषयेण सह अग्रे समाजे आजीविकाः अपि प्राप्तुं शक्नुयात् इति, तर्हि अत्र किञ्चित् संस्कृतमपि पठति, तत्र आजीविकामपि अग्रे गमिष्यति, प्राप्स्यति इति कश्चन व्यावहारिकपक्षः भवितुमर्हति, मध्यमार्गः भवितुमर्हति। अन्यथा वयम् इतो भ्रष्टाः ततो भ्रष्टाः भवामः। अस्माकं छात्राः अपि यदि आजीविकाः न लभ्यन्ते, छात्राः अपि अस्माकं न आगच्छन्ति। अतः अस्माभिः भिन्न प्रकारेण
चिन्तनीयम् इति। एवं तु इदानीन्तन शिक्षा व्यवस्थयापि शास्त्ररक्षणं न भवति। शास्त्ररक्षणार्थं भिन्नप्रकारेणैव अस्माभिः चिन्तनं करणीयं, योजना करणीया, कर्तुमपि शक्यते, तत् करिष्यामः च। परन्तु प्रकृतं छात्रसंख्या वर्धनीया चेत् अस्माभिः तदपि चिन्तनीयं। इदानीं पश्यतु, विश्वविद्यालयस्य स्टेक् होल्डर्स् के सन्ति इति पृच्छति चेत् स्कूल् शिक्षा अपि अस्माकं स्टेक् होल्डर् एव। यतः छात्राः विद्यालयीय शिक्षातः आगच्छन्ति, इतः पुनः रोजगार अपि तत्रैव प्राप्नुवन्ति। संस्कृत विद्यालयाः, महाविद्यालयाः अपि, सम्बद्ध महाविद्यालयाः अपि अस्माकं स्टेक् होल्डर्स् एव। पुनः अग्रे समाजात् अत्र सर्वत्र अस्माभिः केवलं विश्वविद्यालयस्य पाठ्यक्रमं कालम् अवधिं केवलं वयं न चिन्तयेम, पूर्वतनभागमपि चिन्तयेम, वर्तमानभागमपि चिन्तयेम, अग्रिमभागमपि चिन्तयेम। त्रिषु भागेषु अपि अस्माकं यत्र यत्र स्टेक् अस्ति, यत्र यत्र सम्बन्धः अस्ति, तत्र त्रिषु अंशेषु अपि चिन्तनं करणीयम्। एतावत् पर्यन्तं संस्कृतशिक्षणं तावत् सर्वकार आश्रयबलात्, मठमन्दिराणाम् आश्रयबलात्, स्कोरिंग सब्जेक्ट इति आश्रयबलात्, अथवा समाजे विद्यमान संस्कृत अभिमान आश्रयबलात् संस्कृतस्य अद्यपर्यन्तं रक्षणम् अभवत्, आगमनम् अभवत्। इतः परम् एतैः आश्रयैः संस्कृतस्य अग्रे गमनं न भविष्यति। अस्माभिः इदानीं स्पर्धात्मक जगति स्पर्धा करणीया भविष्यति, अन्य गतिः नास्ति। संस्कृतस्य अस्तित्वम् अस्माभिः रक्षणीयं चेत् नान्या गतिः, अन्य उपायः एव नास्ति। अस्माभिः अस्माकं पाठनम् आकर्षकं करणीयं, पाठनम् आकर्षकं करणीयं, पाठ्यक्रमः आकर्षकः करणीयः। अपि च पाठ्यक्रमः, पाठनं, पाठ्यविषयवस्तु लोकोपयोगी भवेत्, जनोपयोगी भवेत्, तत्र आजीविका प्रदायकम् अपि भवेत्। एतत् सर्वं मनसि निधाय अस्माभिः संस्कृत शिक्षणस्य विषये भिन्नमेव चिन्तनं करणीयम्। अत्र शिक्षानीतौ अन्ये अपि बहवः अंशाः उक्ताः, यथा सरलमानक संस्कृतं पाठ्यक्रमादिषु उपयोक्तव्यम् इति तत्र निर्दिष्टमस्ति। तद्विषये भवन्तः जानन्ति एव, राष्ट्रिय संस्कृत परिषदा 5 वर्षेभ्यः प्राक् एवं निर्णयः कृतः यत् शिक्षणस्य माध्यमभाषारूपेण तत्र विश्वविद्यालयेषु महाविद्यालयेषु छात्र अध्यापकानां संवादस्य माध्यमभाषारूपेण, मनोरञ्जन कार्यक्रमादीनां माध्यमभाषारूपेण, शोधप्रबन्धादीनां माध्यमभाषारूपेण सरलमानक संस्कृतस्य प्रयोगः करणीयः। तदर्थं काचित् समितिः रचिता, 5 वैयाकरणानां तत्र सदस्यत्वेन तत्र रामकृष्णमाचार्याः अध्यक्षाः आसन्, गोपबन्धु विश्वमहोदयः, अनन्तरं अर्कना चौधरी महोदय, रमेश कुमार पांडे, जनार्दन हेगड़े इति सर्वे सदस्याः आसन्। तैः सरलमानक संस्कृतं नाम किम् इति संस्तुतिः दत्ता, तत् सर्वकारेण अङ्गीकृतं। पुनश्च राष्ट्रिय संस्कृत केन्द्रीय संस्कृत विश्वविद्यालयस्य जालपुटे तद् उपलभ्यमानमस्ति। गोपालस्वामी कमिटी मध्ये विजन एंड रोड मैप डॉक्युमेंट मध्ये अपि तस्य उल्लेखः कृतः यत् तस्य प्रयोगः करणीयः इति। इदानीं नूतन शिक्षानीतौ अपि तस्य निर्देशः अस्ति, सरलमानक संस्कृतस्य प्रयोगः भवेत् इति। अस्माभिः विद्वद्भिः हार्दं तद् अङ्गीकृत्य तक्षणं तस्य व्यवहारे आनेतव्यं। पुनः संस्कृतस्य संस्कृतमाध्यमेन पाठनं भवेत् इति अत्र निर्देशः दत्तः। एवं प्रकारेण अत्र नूतन शिक्षानीतौ संस्कृत शिक्षणं कथं भवेत् इति विषये बहु अधिकम् उक्तमस्ति। वस्तुतः अत्र संस्कृतज्ञैः अस्माभिः करणीयविषयाः अधिकाः सन्ति। तान् सर्वान् यदि वयं कुर्मः, अन्ते अंशद्वयम् इतोपि अहं निवेदयितुम् इच्छामि यत् काशी शक्तिः इति अहं शब्दप्रयोगं करोमि। काशी शक्तेः उपयोगः सम्पूर्णानन्द विश्वविद्यालयेन करणीयः इति। काशी शक्तिः नाम का इत्युक्ते, काश्यां यावन्तः विद्वांसः सन्ति, एतेषां विदुषां लोकाय, समग्र विश्वाय कथं लाभः भवितुमर्हति, एवं तत् विषये अस्माभिः भिन्न भिन्न पाठ्यक्रमाः चिन्तयितुं शक्यन्ते। भिन्न भिन्न विदुषां भिन्न भिन्न पाठानां वयं ऑनलाइन पाठ्यक्रमान् चिन्तयितुं शक्नुमः। एवं अथवा सामग्री निर्माणे तेषाम् उपयोगः भवितुमर्हति। काशी विदुषाम् उपयोगः,
पुनः सम्पूर्णानन्द विश्वविद्यालयस्य यावन्तः छात्राः सन्ति 50,000 छात्राः सन्ति, अन्यस्य कस्यापि विश्वविद्यालयस्य छात्राः एतावन्तः न सन्ति। एतावतां 50,000 तत्र युवशक्तेः उपयोगः कथम् इति सः द्वितीयः विषयः चिन्तनीयः। तृतीयं, काश्यां यावत्यः अन्यान्यविषयाणां संस्थाः सन्ति, शताधिकसंस्थाः, ताभिः सह मिलित्वा किं किं कर्तुं शक्यते इति चिन्तनं करणीयं। पुनश्च सम्पूर्णानन्द विश्वविद्यालयस्य सम्बद्ध महाविद्यालयाः ये सन्ति तेषां विषये अपि सम्पूर्णानन्द विश्वविद्यालयेन चिन्ता करणीया, तेषां शक्तिवर्धनं पुनरुज्जीवनं पुनरुत्थानम् अस्माभिः चिन्तनीयम्। उत्तरप्रदेशे संस्कृत प्रेमी सर्वकारः अस्ति, तस्य उपयोगः चिन्तनीयः। पुनश्च कस्मिंश्चिदपि सम्पूर्णानन्द संस्कृत विश्वविद्यालयं विहाय अन्यत्र कुत्रापि इंटरनेशनल हॉस्टेल इंटरनेशनल डिपार्टमेंट नास्ति, केवलं भवतां समीपे अस्ति, तस्य अपि वैश्विकरूपेण उपयोगः अस्माभिः चिन्तनीयः। आहत्य अत्र एतेषु सर्वेषु अपि कार्येषु अस्माकं संस्कृतज्ञानं मानसिकता एव बहु मुख्य कारणीभूता भवति। मुख्यरूपेण अस्माकं मानसिकता कीदृशी, पुनः अस्माकं क्रियाशीलता सक्रियता सहभागिता कीदृशी, एतदनुगुणं परिवर्तनं सर्वं भवितुमर्हति। अस्माकं योगदानं बहु अस्ति। यदि वयं संस्कृत प्राध्यापकाः इच्छामः तर्हि वयम् अस्माकं बलेन अस्माकं कर्तृत्वेन वयं बहु किमपि साधयितुं शक्नुमः। अतः अहम् इदानीम् एतद् विशेष निवेदनं करोमि। ज्येष्ठैः युवभ्यः मार्गः कल्पनीयः, नवप्रयोगेभ्यः मार्गः कल्पनीयः। अदैन्य जीवनं संस्कृतेन संस्कृतज्ञैः संस्कृत संस्थाभिः संस्कृत विद्यालय महाविद्यालय विश्वविद्यालयैः अदैन्य जीवनं करणीयम्। एवं पुनरपि सम्पूर्णानन्द संस्कृत विश्वविद्यालयः प्रथमः भवेत् इति निवेद्य, सर्वेषु विषयेषु सम्पूर्णानन्द विश्वविद्यालयः पुनरपि प्रथमः भवेत् इति निवेद्य मम भाषणात् अहं विरमामि। नमो। इदानीं प्रश्नद्वयमस्ति। प्रथमप्रश्नः, माध्यमिक शिक्षणे संस्कृतस्य स्थानं कथं भवेत् इति। संक्षेपेण इदानीं वदामि बिन्दुमात्रेण। विस्तरेण श्वः 11 वादने उत्तरप्रदेश संस्कृत संस्थानस्य आश्रये तत्र कार्यक्रमः, तत्र एतद्विषये विस्तरेण अहं कथयिष्यामि। संक्षेपेण इदानीं कथनं यत् इदानीन्तन शिक्षानीतौ यत् उक्तं तदनुसारं तत्र आरम्भशिक्षणतः अर्थात् तृतीयकक्षातः अथवा पञ्चमकक्षातः त्रिभाषासूत्रस्य आरम्भः भवेत्, भाषात्रयस्य शिक्षणस्य आरम्भः भवेत्, दशमकक्षापर्यन्तम् अपि भवेत् इति तत्र सम्भाव्यते, तत्र कथ्यते। तत्र भवेदपि शिक्षानीति अनुसारं भाषात्रयस्य पाठनस्य नीत्यनुगुणम् अवसरः तृतीयकक्षातः दशमकक्षापर्यन्तं भवेत्। परन्तु तस्य अन्तिमनिर्णयः राज्यानि कुर्वन्ति। राज्याणां का नीतिः भवति इदानीम् अस्माभिः न ज्ञायते। केन्द्रनीतिः तावत् केवलं मार्गदर्शनं करोति इति एकः विषयः। द्वितीयविषयः, भाषात्रयं किं का भाषा इति, तिस्रः भाषाः काः भवेयुः, तं निर्णयमपि राज्यानि कुर्वन्ति। अतः अग्रे एव यदा राज्यानि स्कीम् आफ् स्टडीस् निर्मान्ति तदा एव स्पष्टं भविष्यति एतद्विषये। नीत्यानुसारं तु विकल्पः अस्ति। माध्यमिकशिक्षणस्य अन्तिमनिर्णयस्य कथम् इत्युक्ते प्रथमम् इदानीं नीति आगता, इतः परं नेशनल करिकुलम फ्रेमवर्क राष्ट्रीय पाठ्यचर्या प्रकाशिता भवेत्। तदनुगुणं एजुकेशन बोर्ड सेकेंडरी एजुकेशन बोर्ड्स स्कीम ऑफ स्टडीज प्रकाशयन्ति। तदनन्तरं पाठ्य पुस्तकानां रचना भवति, अनन्तरं शिक्षक प्रशिक्षणं भवति। एवं द्वित्रवर्षेषु एतत् भवति। परन्तु एकः अंशः अस्माभिः ज्ञातव्यः यत् अत्र शिक्षानीतौ एकः विकल्पः दत्तः। षष्ठ-सप्तमकक्षयोः छात्रः भाषा एकां वा भाषाद्वयं वा परिवर्तयितुं शक्नोति इति विकल्पः दत्तः। यदि संस्कृतशिक्षणम् आकर्षकमस्ति, छात्रः पञ्चमकक्षातः वा ततः पूर्वं वा यः संस्कृतपठनम् आरब्धवान्
संस्कृतपाठनम् आकर्षकम् अस्ति चेत् अनुवर्तनं कुर्यात्, आकर्षकं नास्ति चेत् अन्यभाषां स्वीकुर्यात् इति एकः उपायः वा अपायः वा लाभः वा नष्टं वा किमपि अस्ति। तथैव अन्यभाषा पाठनतः संस्कृतपाठनम् अधिक आकर्षकमस्ति तर्हि अन्यभाषाः परित्यज्य संस्कृतम् आगच्छेत्। एवं संस्कृतं त्यक्त्वा गमने अथवा अन्यत् त्यक्त्वा संस्कृतं प्रति आगमने उभयत्र शिक्षकाणाम् अस्माकं पाठनम् आकर्षकम् उत न इति एतदनुसारं निर्णयः भविष्यति। अतः विकल्पः अस्ति वा न वा इत्यपेक्षयापि पाठनम् आकर्षकम् अस्ति उत न इति एतद् अधिकमहत्त्वभूतं। तथैव नवम दशम सेकेंडरी एजुकेशन मध्ये नवम दशम कक्षयोः अथवा एकादश द्वादश कक्षयोः अग्रे उत्तरोत्तरं तत्र विदेशी भाषाः स्किल्स इत्यादि विषयैः सह विकल्परूपेण संस्कृतं भवेत् इति भाति। इदानीन्तन एतत् पश्यामः तर्हि तत्रापि संस्कृतेन स्पर्धा करणीया भविष्यति। यदि अस्माकं पाठनम् उत्तमम् अस्ति, अस्माकं संस्कृतविषयक परसेप्शन बिल्डिंग उत्तमं भविष्यति, तर्हि वयं संस्कृतछात्रान् प्राप्नुयामः। नो चेत् ते विदेशी भाषां पठितुं स्किल्स् पठितुं गच्छेयुः। तर्हि शिक्षकाणाम् अस्माकं प्रचारकौशलम् अनुगुणं संस्कृतस्य भविष्यमस्ति माध्यमिकशिक्षायाम्। अयं प्रथमः विषयः। द्वितीयविषयः यत् तत्र एकस्मिन् विश्वविद्यालये पठन् कश्चन अन्यत्र विश्वविद्यालयं गन्तुं शक्नोति वा इति यावत् अहम् अवगतवान् अत्र एक्सिट पॉइंट्स एंट्री पॉइंट्स बहु दत्तानि। मध्ये मध्ये यत्र कुत्रापि एकं पाठ्यक्रमं पठन् सः तद् मध्ये परित्यज्य तत् क्रेडिट्स् स्वीकृत्य अन्य पाठ्यक्रमं गन्तुमपि अवसराः कल्प्यन्ते। परन्तु एतादृशस्थित्याः आगमनाय बहूनि वर्षाणि आवश्यकानि, यतः विश्वविद्यालयैः एतदर्थं क्रेडिट ट्रान्स्फर व्यवस्था इत्यादि चिन्तनीया, समकक्षता कश्चन कालः भवेत्। परन्तु तस्यां दिशि भारतं गच्छत् अस्ति। प्रधानमन्त्री महोदयः अपि तस्य भाषणे एतद्विषये बहु उक्तवान्। एक्सिट पॉइंट्स एंट्री पॉइंट्स बहु दत्तानि, मध्ये मध्ये बहुत्र एतादृश मल्टिपल एक्सिट पॉइंट्स मल्टिपल एंट्री पॉइंट्स दत्तानि, तदेकम् एतस्य वैशिष्ट्यम् इति। तत्रापि एवमेव संस्कृतं यदि आकर्षकं नास्ति अथवा उपयोगी इति सः न चिन्तयति छात्रः, वर्तमान जॉब मार्केट मध्ये अहं जॉब प्राप्तुं न शक्नोमि इति यदि छात्रः मध्ये शिक्षण मध्ये चिन्तयति, संस्कृतं परित्यज्य अन्यत्र गन्तुं शक्नोति अथवा अन्यत् परित्यज्य अत्र आगन्तुं शक्नोति। एवं उच्चशिक्षायामपि इतः परं संस्कृतज्ञैः स्वकर्तृत्वेन गुणैः परिणामकारितया उपयोगिततया अस्माभिः अस्माकं स्थानं रक्षणीयं वा प्राप्तव्यं वा भविष्यति।